नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्पविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोहा ग्राहग्रासैककर्मणे। अस्तु। द्वैतविवेकप्रकरणे अस्माभिः जीवसृष्टस्य द्वैतस्य बन्धहेतुत्वं ज्ञातम्। अन्ते च इदमपि ज्ञातम्, अनिवृत्ते ईशसृष्टे द्वैते तस्य मृषात्मतां बुद्ध्वा ब्रह्माद्वयं बोद्धुं शक्यं वस्त्वैक्यवादिनः इति। अस्य अयमर्थः, ईश्वरसृष्टं द्वैतं न बन्धहेतुः, ईश्वरसृष्टं जगत् तथैव भवतु, तावता अद्वैतब्रह्मणः न कोऽपि बाधः, यतः द्वितीयवस्तु सद्भावे खलु अद्वैतस्य भङ्गः। द्वितीयं वस्तु मिथ्या चेत् तर्हि अद्वैतम् अद्वैतमेव। मिथ्याभूतं किञ्चित् प्रतीयते इत्येतावता तेन वस्तुतः अद्वितीये ब्रह्मणि सद्वैतत्वं न प्रसज्यते। यथा शुक्तौ रजतं प्रसक्तं, कीदृशं तत्? मिथ्या रजतम्। अत एव शुक्तितत्त्वस्य भङ्गो नास्ति। एवमेव अद्वैतं ब्रह्म तस्य च न कोऽपि बाधः द्वैते सत्यपि, यतः तद्वैतं मिथ्या। अतः द्वैतस्य मिथ्यात्वबोधनेन प्रतीतस्यापि द्वैतस्य अद्वैतब्रह्म बाधकत्वं नास्ति इति एतावदस्माभिः ज्ञातम्। तत्र एवं शङ्का क्रियते, न अद्वैतमृषात्वज्ञानम् अद्वैतज्ञानप्रयोजकम्, अपि तु तन्निवारणमेव इत्यभिनिवेशमानं प्रत्याह। एवं शङ्का क्रियते, द्वैतस्य मृषात्वज्ञानं, द्वैतं मिथ्या इति ज्ञानम् इदम् अद्वैतज्ञानं प्रति कथं प्रयोजकं, कथम् उपकारकं स्यात्? अद्वैतस्य उपकारकं किं? द्वैताभावः। इदं प्रसिद्धं वर्तते, अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वादिति। द्वैतस्य अभावे सति ब्रह्म अद्वैतम्, अतः द्वैतं निवर्तनीयम्। द्वैतं निवृत्तं चेत् तर्हि अद्वैतं ब्रह्म अद्वैतम् इति यद्यपि भाति, किन्तु यद् वाक्यमिदानीम् उदाहृतम्, अद्वैतसिद्धेः द्वैतमिथ्यात्वसिद्धिपूर्वकत्वात्, द्वैतस्य मिथ्यात्वमेव साधनीयं वर्तते। द्वैतम् अस्ति न निवृत्तम् इति कारणात्, अथवा द्वैतं निवृत्तम् इति वा कारणम् अद्वैतज्ञानं प्रति न उपकारकम्। तदपि भवतु नाम, किन्तु यस्मात् ईश्वरसृष्टं द्वैतम् अस्माभिः निवर्तयितुं न शक्यते, तस्मात् भवतु नाम ईश्वरसृष्टं द्वैतं तस्य मिथ्यात्मज्ञानमात्रेण अद्वैतज्ञानं प्राप्तुं शक्यते इति समाधानं वदति। श्लोकः
प्रलये तन्निवृत्तौ तु गुरुशास्त्राद्यभावतः विरोधिद्वैताभावेऽपि न शक्यं बोद्धुमद्वयम्। द्वैताभावमात्रेण अद्वैतं ब्रह्म ज्ञातम् इति वक्तुं न शक्यते। तत्र इदं वदति व्याख्यानं प्रलये प्रलयावस्थायां तन्निवृत्तौ तु तस्य द्वैतस्य निवृत्तौ सत्यां तु विरोधिद्वैताभावेऽपि अद्वैतज्ञानविरोधित्वेन भवदभिमतस्य द्वैतस्य निवारणे सत्यपि गुरुशास्त्राद्यभावतः गुरुशास्त्रादिरूपस्य ज्ञानसाधनस्य अभावात् धेतुः अद्वयं वस्तु बोद्धुं शक्यं न भवति। अतस्तन्निवारणम् अप्रयोजकम् इति भावः। अस्य अयमर्थः द्वैतं निवृत्तं द्वैतनिवृत्तिः अद्वैतज्ञानम् उपकरोति इति न। द्वैतनिवृत्तौ सत्यामपि अद्वैतज्ञानं न जायते इति दृष्टम्। कुत्र? प्रलये तन्निवृत्तौ तु प्रलयः जातः। प्रलयः जातश्चेत् पुनः सृष्टिः भवत्येव। यथा रात्रिर्जाता पुनः दिवाकालः भवत्येव। अथवा स्थूलशरीरं नष्टं मरणं पुनः जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च पुनर्जन्म भवत्येव। तद्वत् प्रलयः जातश्चेत् तावता मुक्तिः जाता अद्वैतं ब्रह्म सिद्धमिति न। प्रलयः जातश्चेत् पुनरेव सृष्टिर्भवत्येव। इदानीं तात्कालिकद्वैतशान्तिः इयं प्रागुक्तरीत्या तात्कालिकद्वैतशान्तिः द्वैतस्य तात्कालिकः अभावः प्रलयकाले। किन्तु तत्र द्वैतनिवृत्तिः यद्यपि वर्तते तथापि गुरुशास्त्राद्यभावतः तत्र अन्यत् किं जातम् इत्युक्तौ यद्यपि तत्र द्वैतं नास्ति अतः अद्वैतज्ञानं भवितुम् अर्हति इति भाति। किन्तु द्वैतस्य निवृत्तावपि सर्वमपि द्वैतं खलु निवृत्तम्। सर्वमित्युक्तौ सर्वमेव निवृत्तं। यदस्य बाधकं यच्च साधकं सर्वं निवृत्तं। तदा किं जातं? यज्ञानसाधनम् अस्ति तदपि निवृत्तं। ज्ञानसाधनं किं भवति इति चेत् ज्ञानसाधनं यथा शमदमादिकम् एवं साधनचतुष्टयम् एवं प्रसिद्धम्। तथा च प्राधान्येन वदामश्चेत् शास्त्रं गुरुः गुरुपदिष्टं वाक्यं ज्ञानं जनयति। गुरुपदिष्टं वाक्यं नाम श्रुतिः तदेव शास्त्रम्। तथा च गुरुः शास्त्रम् अथवा गुरुपदिष्टं शास्त्रम् एतद् यद्यपि ज्ञानस्य उपकारकं किन्तु प्रलयदशायां सर्वस्यापि अभावात् इदमपि नास्ति। तेन किं जातं? गुरुशास्त्रादिरूपस्य ज्ञानसाधनस्य अभावात् ज्ञानं कथम् उत्पद्येत? ज्ञानोत्पत्तौ सत्यां खलु मोक्षः अथवा ज्ञाननिवृत्तिः। ज्ञानोत्पत्तिं प्रति ज्ञानसाधनम् अपेक्षितम्। ज्ञानम् अस्ति तर्हि अद्वयम् अथवा अद्वैतं ब्रह्म सिद्धम्। ज्ञानं नास्ति चेत् तर्हि अद्वैतं ब्रह्म न सिद्ध्यति। किमर्थं प्रलयदशायां ज्ञानं नास्ति? यस्मात् ज्ञानसाधनं नास्ति। गुरुशास्त्रादीनां ज्ञानहेतूनाम् अभावात् तत्र यद्यपि द्वैतनिवृत्तिर्वर्तते तथापि अद्वैतब्रह्मसिद्धिस्तु न जाता। तस्यां दशायां विरोधिद्वैताभावेऽपि विरोधिद्वैतस्य अभावः अद्वैतब्रह्मविरोधितया यदुत्प्रेक्ष्यते द्वैतं तन्नास्ति यद्यपि तथापि न शक्यं बोद्धुमद्वयम्। अद्वयं बोद्धुं न शक्यं। यथा कश्चन महत्या वेदनया पीडितः वर्तते तस्य पीडा निवारणार्थं किमपि ट्याब्लेट् दत्तं वर्तते गुलिका दत्ता अस्ति। तदानीं किं भवति? यावत् तस्य सामर्थ्यं वर्तते गुलिका कार्यं करोति तावत् पर्यन्तं सः वेदनां नानुभवेत् पुनरेव वेदनाम् अनुभवत्येव। तद्वत् प्रलयदशायां द्वैतं नास्ति चेदपि पुनः सृष्टिर्भवत्येव। तदानीं पुनर्द्वैतमपि भवति।
तस्मात् द्वैतनिवृत्तिः अद्वैतब्रह्मसिद्धिं प्रति कारणम् इति न वक्तव्यम्, किन्तु द्वैतमिथ्यात्मनिष्ठै एव कारणम्। अग्रे वदति तथापि सति द्वैते कथम् अद्वैतज्ञानम् इत्याशङ्क्याः। पुनः शङ्कते द्वैते सति कथम् अद्वैतज्ञानम्, भूतले घटः अस्ति चेत् कथं घटाभावज्ञानं जायेत? यदि तथा भवति, सत्यपि घटे घटाभावज्ञानं भवति, तर्हि तज्ज्ञानं भ्रान्तिरेव स्यात्। परमात्मकं तु ज्ञानं घटे सति घटाभावज्ञानं परमात्मकं न भवति। तद्वत् द्वैतम् अस्ति चेत् तर्हि ब्रह्म तेन सह द्वैतं जगत् इति वर्तते, तर्हि द्वैतजगतः सद्भावात् ब्रह्म अद्वैतं न भवेत् इति शङ्का। तदा उच्यते अबाधकं साधकं च द्वैतमीश्वरनिर्मितम् अपनेतुमशक्यं चेत् यास्तां तद्दृश्यते कुतः। व्याख्याने अबाधकमिति ईश्वरनिर्मितं द्वैतम् अबाधकं तन्मृषात्वज्ञानेनैव अद्वैतज्ञानोत्पत्तेरुक्तत्वात्। एवमुच्यते ईश्वरनिर्मितं द्वैतं न बाधकं, यतः जीवनिर्मितं द्वैतं बाधकं, मनोमयः धीमयः पदार्थः बाधकः इति पूर्वमुक्तम्। अतः ईश्वरसृष्टं तु अबाधकं। तदस्ति चेदपि तस्य मिथ्यात्वज्ञानेनैव अद्वैतज्ञानम् उत्पत्तुम् अर्हति। अस्ति इत्येतावता तद् मिथ्या इति ज्ञातं चेत् तर्हि मिथ्यात्वेन निश्चितं वस्तुतत्त्वस्य बाधकं न भवति। तस्मात् ईश्वरसृष्टं द्वैतम् अबाधकम्। साधकञ्च पुनश्च साधकमपि तत् कथं कुरुशास्त्रादिरूपस्य पूर्वमुक्तम्। इदानीं ज्ञाने सति न गुरुः न शिष्यः न न शास्ता इत्येवं तादृशभेदोऽपि निवृत्तो भवति। गुरुशिष्यादिरूपस्य भेदस्यापि निवृत्तिर्भवति। ज्ञानात् पूर्वं तु कश्चन गुरुर्भवेत्, सः शास्त्रमुपदिशेत्, तदेव ज्ञानम् उत्पद्यते। अतः गुरुशास्त्रादिरूपं द्वैतं तदानीम् अपेक्षितम्। यदि तदपि नास्ति तर्हि कथं ज्ञानम् उत्पद्येत? तस्मात् तत् द्वैतम् इत्येतावता ईशसृष्टं, जीवसृष्टस्य तु बाधकत्वमस्त्येव, ईशसृष्टे द्वैतेपि तद्द्वैतमित्येतावता सर्वमपि द्वैतं बाधकमेव न साधकमिति वक्तुं न शक्यते गुरुशिष्यादिरूपस्य द्वैतस्य ज्ञानसाधनत्वात्। अतः आकाशादिरूपद्वैतम् अस्माभिरपनेतुम् अशक्यञ्च। अबाधकं साधकञ्च यत् ईश्वरनिर्मितं द्वैतं तदपनेतुम् अशक्यम्। ईश्वरनिर्मितं द्वैतं जीवेन निवर्तयितुं न शक्यते। आकाशादिप्रपञ्चः ईश्वरेण सृष्टः अस्ति, तर्हि कश्चन जीवः कथं तं प्रपञ्चं निवर्तयेत्? ज्ञानी निवर्तयितुं शक्नोति खलु इति चेत् ज्ञानी अपि ज्ञानेन स्वस्य अज्ञानं निवर्तयति, तावता ईश्वरसृष्टं प्रपञ्चं सा कथं निवर्तयति? स तु अस्त्येव। तस्मात् ईश्वरसृष्टं द्वैतं तत् तथैव भवतु, तावता अस्य बाधः कोऽपि न जायते यस्मात् तन्मिथ्या। यथा लोके सर्पात् भीतिर्जायते, रज्जौ सर्पस्य भ्रान्तिर्जाता अयं सर्पः इति, तदानीं भीतिर्जाता। अनन्तरं ज्ञातं तत् रज्जुरेव सर्पः नास्ति इति। यदा ततः परमपि इयं रज्जुरेव न तु सर्पः इति ज्ञानं यद्यपि जातं, ततः परमपि सा रज्जुः सर्पत्वेन प्रतीयेत, तथापि तन्मिथ्या इति ज्ञातत्वात् प्रतीयमानोऽप्ययं सर्पो मिथ्या इति निश्चयः वर्तते चेत् तर्हि तस्मात् सर्पात् भयं न जायते। तद्वत् ईश्वरनिर्मितं द्वैतं मिथ्या इति निश्चितं चेत् तद्द्वैतं बाधकं न भवति। तद् अस्माभिः अपनेतुम् अशक्यम्। ईश्वरनिर्मितं द्वैतं वयं निवर्तयितुं न शक्नुमः, तत् तथैव तिष्ठति।
अपनेतुम् अशक्यञ्चेत् त्यास्तां तद्दृश्यते कुतः अशक्यञ्च इति हेतोः तद्वैतम् आस्तां तद्वैतं तथैव भवतु नाम अद्वैतब्रह्मसिद्ध्यर्थं द्वैतप्रपञ्चः निवर्तनीयः इति न वयं वदामः अस्तु तथैव तथापि तदस्माकं बाधकं न भवति तस्य मिथ्यात्वेन अस्माभिः ज्ञातत्वात् अतः तत् दृश्यते कुतः कुतः तद् दृश्यते कुत्र तत्र द्वेषः किमर्थं तत्र द्वेषः क्रियते अग्रे इदानीं जीवसृष्टद्वैतं विभजते पुनरेव जीवसृष्टं द्वैतमेव अनुवर्तयति प्रथमतः तत्र विभागः क्रियते जीवसृष्टे द्वैते जीवद्वैतं तु शास्त्रीयम् अशास्त्रीयमिति द्विधा उपाददीत शास्त्रीयम् आतत्त्वस्यावबोधनात् कोऽर्थः जीवद्वैतं तु शास्त्रीयम् अशास्त्रीयमिति द्विधा अर्थः स्फुटः जीवेन सृष्टं द्वैतं शास्त्रीयम् अशास्त्रीयं चेति द्विविधम् किं शास्त्रीयं किम् अशास्त्रीयम् इति अग्रे स्वयं ग्रन्थकारः कथयिष्यति तथा च अत्र केवलं विभागमात्रं क्रियते जीवसृष्टं द्वैतं शास्त्रीयम् अशास्त्रीयं चेति द्विविधम् अनयोर्मध्ये उपाददीत किं शास्त्रीयं किं तद्विविधमपि सदा हेयमेव नेत्याः जीवसृष्टं द्वैतम् इत्येतावता तदपि सर्वं सर्वदा हेयमिति न वदामः तत्रापि उपाददीत शास्त्रीयम् उपाददीत स्वीकुर्वीत शास्त्रीयं यथा पूर्वोक्तरीत्या गुरुशास्त्रादि बोधा गुरुशास्त्रादिकं तु ईश्वरेण सृष्टं खलु न जीवेन इति चेत् सत्यं कदापि यदा गुरुः वेदान्तवाक्यम् अथवा शास्त्रम् उपदिशति ततः परं जीवेन खलु ज्ञानं प्राप्तव्यं वर्तते जीवेन ज्ञानं प्राप्तव्यं चेत् ज्ञानसाधनं श्रवणादिकमपि जीवेनैव कर्तव्यं यः फलमिच्छति सः साधनमनुतिष्ठे फलं च ज्ञानं तर्हि ज्ञानसाधनं श्रवणादिकं तत् केन कर्तव्यं यः जीवः ज्ञानम् इच्छति तेनैव तस्मात् उपाददीत शास्त्रीयम् अनेन कर्तव्यं वर्तते तत् अनेन उपादातव्यं स्वीकर्तव्यमेव श्रोतव्यः श्रवणादिकं कर्तव्यं श्रुतिरेवाह श्रोतव्यो मन्तव्यो निदिध्यासितव्य उपाददीत शास्त्रीयं आतत्त्वस्यावबोधना तर्हि तत् कियत्पर्यन्तम् अनुष्ठेयं श्रवणादिकम् इति चेत् आतत्त्वस्यावबोधना तत्त्वस्य अवबोधपर्यन्तं ज्ञानोत्पत्तिपर्यन्तं श्रवणादिकं कियत्पर्यन्तं कर्तव्यम् इति चेत् श्रवणादिकं हि साध्यं साधनं तद् यावत् साध्यं न साधयति तावदनुष्ठेयम् आवृत्ति रसकृदुपदेशात् इति सूत्रकारः वदति तस्य अयमर्थः यथा धान्योत्पत्तिरूपं दृष्टं फलं धान्योत्पत्तिर्नाम तुषविमोकः तुषविमोकरूपं दृष्टं फलं यस्य वर्तते अवघातस्य अवघाते सति तण्डुलः निष्पद्यते तुषविमोको भवति तदानीं सः तुषविमोकः अवघातजन्यः अवघातः साधनं स च अवघातः कियत्पर्यन्तं कर्तव्यः इति चेत् यावत् तुषविमोको न भवति तावत् कर्तव्यम् यतः फलसिद्ध्यर्थं हि साधनानुष्ठानं फलं च तुषविमोकः सिद्धश्चेत् तर्हि इतः परं पुनः अवघातस्य अपेक्षा नास्ति तद्वत् इह श्रवणादीनां फलं किमित्युक्तौ ज्ञानं साक्षात्कारः यदि साक्षात्काररूपं ज्ञानम् उत्पन्नं फलं सिद्धं तर्हि ततः परम् अपेक्षा न स्यात् किन्तु पूर्वं तु अपेक्षते तुषविमोकानन्तरम् अवघातः नापेक्षेत तुषविमोकपर्यन्तं तु अपेक्ष्यते तस्मात् आतत्त्वस्यावबोधनात् आङ् इत्युपसर्गः वर्तते आङ् मर्यादाभिविद्योः इति प्रसिद्धम्
तेन विना मर्यादा तेन सह अभिवृद्धिः यच्च आमुक्ते संसारः इत्युच्यते। तत्र मुक्तिं विना मुक्तिपर्यन्तं संसारः तद्वत् तत् आतत्त्वस्यावबोधनात् तत्त्वस्य अवबोधनात् साक्षात्कारोत्पत्तिपर्यन्तं शास्त्रीयम् उपाददीत श्रवणादिकम् उपाददीत। श्रवणादिकमिति उक्तमिदानीम् अग्रे वक्ष्यमाणं मनसि निधाय तदेव ग्रन्थकारः विशदयति किं तच्छास्त्रीयं द्वैतं यदुपादेति इत्याकाङ्क्षायामः आत्मब्रह्मविचाराख्यं शास्त्रीयं मानसं जगत् बुद्धे तत्त्वे तच्च हेयम् इति श्रुत्यनुशासनम्। आत्मब्रह्मविचाराख्यं शास्त्रीयं मानसं जगत् जीवसृष्टिं यदिदं मानसं जगत् तच्च शास्त्रीयम् अशास्त्रीयमिति द्विविधं। तत्र शास्त्रीयं नाम आत्मब्रह्मविचारः। आत्मब्रह्मविचारो नाम कः तदपि व्याख्यानकाराः स्फुटीकुर्वन्ति। प्रत्यग्रूपस्य ब्रह्मणः विचाराख्यं यच्छ्रवणादिकं तच्छास्त्रीयं मानसं जगदित्यर्थः। आत्मा कथं ब्रह्म आत्मनः ब्रह्मत्वविचार ब्रह्मजिज्ञासा इति खलु उच्यते सूत्रम् अथातो ब्रह्मजिज्ञासा। केयं ब्रह्मजिज्ञासा अथवा कोऽयं ब्रह्मविचारः इत्युक्तौ आत्मनो जीवस्य ब्रह्मत्वविचारः। अत एव ब्रह्मविचारः इत्युच्यते। एवं शारीरकमीमांसा इत्युच्यते। ब्रह्ममीमांसा शारीरकमीमांसा। ब्रह्म ब्रह्म शारीरकः जीवः इदम् उभयं कथम् एकं भवति इति चेत् यस्मात् शारीरको जीवो ब्रह्मैव तस्मात् शारीरकमीमांसा नाम ब्रह्ममीमांसा। तद्वत् जीवब्रह्मविचारो नाम जीवः कथं ब्रह्म इति उपनिषद्वाक्यान्यादाय यः विचारः क्रियते तदेव श्रवणं मननं निध्यासनं वा तत् उपादातव्यम्। प्रत्यग्रूपस्य ब्रह्मणः विचाराख्यं प्रत्यग्रूपेण ब्रह्मैव अत्र शरीरे तिष्ठति इति यच्छ्रवणादिकं तच्छास्त्रीयं शास्त्रीयं मानसं जगत्। तत्र काचित् शङ्का क्रियते ननु आतत्त्वस्यावबोधनात् इत्युक्तम् अनुपपन्नं तत्त्वज्ञानपर्यन्तं श्रवणम् इति काचित् सीमा कृता भवति। एवं सीमाकरणं कथं सङ्गच्छते इति शङ्का। यतः कियत्पर्यन्तं श्रवणादिकं कर्तव्यम् इति स्मृतिर्वदति आसुप्तेरामृतेः कालं नयेद् वेदान्तचिन्तया इत्युक्तत्वात्। स्मृतिर्वदति आसुप्तेरामृतेः कालं नयेद् वेदान्तचिन्तया दद्यान्नावसरं किञ्चित् कामादीनां अनागति इति उत्तरार्धम्। इदानीं पूर्वार्धं स्वीकृत्य विचारयामः। अस्य अर्थः कः? आसुप्तेः आमृतेः वेदान्तचिन्तया कालं नयेत्। वेदान्तचिन्ता वेदान्तविचारः कियत्पर्यन्तं कर्तव्यः इति चेत् आसुप्ते एकस्मिन् दिने यथा छात्राः पृच्छन्ति खलु परीक्षा यदा सन्निहिता कियत् समयपर्यन्तं मया अध्ययनं कर्तव्यं दशवादनपर्यन्तम् एकादशवादनपर्यन्तम् इत्येवं सीमा क्रियते। तद्वत् मुमुक्षुः ज्ञानम् इच्छति सः कियत्पर्यन्तं श्रवणादिकं कुर्यात् एकस्मिन् दिने इति चेत् तत्र उच्यते आसुप्ते सुप्ति सुषुप्तिपर्यन्तमपि सः श्रवणादिकं कुर्यात्। सुषुप्तिपर्यन्तं नाम स्वप्नेपि कुर्यात्। स्वप्नेपि यस्य मनः ब्रह्मैव चिन्तयति स एव अग्रे साक्षात्कारं प्राप्नोति। अतः यथा जागृतदशायां तथैव स्वप्नेपि यथा जीवब्रह्मविचारः आगच्छेत् तादृशसंस्कारः मनसि दृढतया उद्भवेत्। तथा सत्येव अग्रे
ज्ञानम् उत्पत्स्यते तस्मात् आसक्ते सर्वदा वेदान्तविचारः अतएव खलु इदानीं सन्न्यासः कुतः स्वीक्रियते ज्ञानार्थं सन्न्यासः अपेक्षितः यदि सन्न्यासी भूत्वा श्रवणादिकं करोति इति वयं पश्यामः किमर्थं तथा कर्तव्यम् इत्युक्तौ एतदेव तत्र कारणं सन्न्यासी भूत्वा सः आसक्तेः ब्रह्मविचारमेव कुर्यात् एवं कति दिनपर्यन्तम् इति चेत् अत्र सीमा नास्ति आमृतेः मरणपर्यन्तमपि एवमेव दिने सर्वस्मिन् समये एतदेव कर्तव्यम् जीवने सर्वस्मिन् समये जीवने इत्युक्तौ मरणपर्यन्तं तावत्पर्यन्तमपि वेदान्तविचारः कर्तव्यः इति तत्र स्मृतौ उक्तम् अतः शङ्का जायते अत्र भवद्भिः सिद्धान्तिभिः ज्ञानोत्पत्तिपर्यन्तम् इत्युच्यते स्मृतौ उच्यते मरणपर्यन्तम् इति कथम् एतत् सम्भवति इति शङ्का तदा वदति बुद्धे तत्त्वे तच्च हेयम् इति श्रुत्यनुशासनम् बुद्धे तत्त्वे तत्त्वे बुद्धे सति ज्ञाते सति ब्रह्मज्ञानं यदि जातं तत्त्वे ब्रह्मात्मैक्यलक्षणे बुद्धे सति ज्ञाते सति साक्षात्कृते सति ब्रह्मात्मैक्यसाक्षात्कारः जातः तर्हि बुद्धे तत्त्वे तच्च हेयम् इति श्रुत्यनुशासनम् ज्ञानोत्पत्तिर्जाता चेत् तर्हि ज्ञानसाधनमपि हेयम् इति श्रुतिर्वदति अतः साधनं हि साध्यसिद्ध्यर्थं साध्यमेव सिद्धं चेत् किमर्थं पुनः किं क्रियते पुनः साधनेन अतः ज्ञानोत्पत्तिपर्यन्तं श्रवणादीनाम् अनुष्ठानम् तत् कथं सम्भवति पुनः शङ्कते तर्हि आसुक्तेरिति वाक्यस्य का गतिः वाक्यमुदाहृतं खलु आसुक्तेरामृतेः कालमिति तस्य कोऽर्थः इति चेत् उच्यते उत्तरार्धं पश्यन्तु दद्यान्नावसरं किञ्चित् कामादीनां मनादपि इति पूर्वार्धे कामाद्यवसरप्रदानस्य निषिद्धत्वात् तत्परतयैव इति वदामः तदा उच्यते दद्यान्नावसरं किञ्चित् कामादीनां मनादपि सुषुप्तिपर्यन्तं वेदान्तविचारः मरणपर्यन्तं वेदान्तविचारः इति किमर्थमुच्यते इति चेत् यदि वेदान्तविचारं न करोति तर्हि मनः तूष्णीं तिष्ठति वा मनः कदापि तूष्णीं न तिष्ठति सर्वदापि यत्किञ्चित् विचारयति यत्किञ्चित् ज्ञानं तत्र उत्पद्यते अतः मनसः ईदृशः स्वभावः यदा वर्तते तदा किञ्चित् कालपर्यन्तं वा यदि वेदान्तविचारं त्यजामः तदा मनः वेदान्तविचारः त्यक्तश्चेत् झटिति लौकिकविचारे प्रवृत्तो भवति लौकिकविचारो नाम कः इति चेत् यथा अन्येषां धन स्त्रियादि विषयेषु इच्छा भवति तत्र विचारः जायते तद्वदेव अस्यापि मनः तादृशविषयेषु प्रवर्तते लौकिकसुखसाधनेषु कथं मया तत् प्राप्तव्यम् इति विचारं करोति मनः तस्मात् मनः कथञ्चिदपि ईषदपि आत्मविचारं विहाय अनात्मविषयेषु न प्रवर्तेत इत्येतदर्थं दद्यान्नावसरं किञ्चिदपि अवसरं मनागपि दद्यान्नावसरं मनागपि कामादीनाम् अवसरं न दद्यात् ईषत् अवसरः दीयते चेत् तदेव प्रथमं प्राप्तावसरः स एव क्रमेण दिने दिने वर्धमानो भवति क्रमेण वेदान्तविचारः न्यूनः लौकिकविचारः अधिकः इत्येवं विपरीतं जायते तस्मात् कथमपि लौकिकविचाराः कामादयः मनसि यथा न प्रविशेयुः तथा सर्वदा आसक्तेः आमृतेश्च कालं वेदान्तचिन्तया नयेदित्युच्यते एवञ्च
ब्रह्मज्ञानोत्पत्तिनन्तरमपि कर्तव्यमिति तस्य अर्थो न। तस्य अयमर्थः कामादीनां मनसि प्रवेशो मा भूत्। अतः यदि ज्ञानमुत्पन्नं चेत् अज्ञानमेव निवृत्तम्, अज्ञानं निवृत्तं चेत् अज्ञानप्रभवं सर्वं निवृत्तं, कामादयोऽपि निवृत्ताः, तर्हि कामादीनाम् अवसरप्राप्तिर्नास्ति। तस्मात् एवम् अस्माभिः तत्त्वज्ञानपर्यन्तम् इति सीमा क्रियते। अतो न काप्यनुपपत्तिरिति भावः। एच बुद्धे तत्त्वे तच्च हेयं, तच्च इत्युक्तौ जीवसृष्टं शास्त्रीयं मानसं जगत् तदपि हेयं त्यक्तव्यमिव इति श्रुत्यनुशासनं, श्रुत्या उपदिष्टं। कास्ता श्रुतयः याः जीवसृष्टस्य शास्त्रीयस्य त्यागं वदन्ति इति क्रमेण दर्शयति। प्रथमतः तत्त्वबोधोत्तरकालं तद्धेयत्वप्रतिपादनपराः श्रुतिः उदाहरति एवं वाक्यम् अन्यासु उपनिषत्सु विद्यमानम् इदम् एकं वाक्यं वदति, शास्त्राण्यधीत्य मेधावी अभ्यस्य च पुनः पुनः परमं ब्रह्म विज्ञाय उल्कावत्तान् यथोत्सृजे इति वर्तते। अयमर्थः तत्र अप्रसिद्धाः काश्चन उपनिषदः वर्तन्ते। अमृतबिन्दूपनिषत्, ब्रह्मबिन्दूपनिषत्, जाबालोपनिषत् इत्येवं। तत्र अमृतबिन्दूपनिषदिदम् उक्तं किमिति, शास्त्राण्यधीत्य मेधावी अभ्यस्य च पुनः पुनः। ज्ञानोत्पत्त्यर्थं शास्त्रम् अपेक्षितं न वा? अवश्यम् अपेक्षते। शास्त्रं विना ज्ञानं न जायते। तेव खलु मुमुक्षवोऽपि शास्त्रस्य अध्ययनं कुर्वन्ति। कुतः? तेषां यदपेक्षितं ज्ञानं, प्रमात्मकं ज्ञानं, तच्च प्रमात्मकं प्रमाणाधीनं, प्रमाणं च शास्त्रम्। अतः शास्त्रं तु अध्येतव्यमेव। मेधावी शास्त्राणि अधीत्य न केवलम् अध्ययनं, पुनः पुनः तस्य आवृत्तिरसत्वोपदेशः, अभ्यस्य च पुनः पुनः। एवं करणे सति किं फलं सिद्ध्यति? परमं ब्रह्म विज्ञाय, परमस्य ब्रह्मणः विज्ञानं सम्भवति, परब्रह्मणः साक्षात्कारो जायते। अनन्तरम् उल्कावत्तान् यथोत्सृजे। अनन्तरम् उल्का इत्युक्तौ अग्नेः कणः। यदि कश्चित् स्वस्य अंके शरीरे वा उल्का पतिता चेत् झटिति तत् निवारयति, दाहो भवति इति कारणेन। तद्वत् यदा परमं ब्रह्म विज्ञातम्, इतः परं शास्त्रस्य कापि अपेक्षा नास्ति। अतः तत् शास्त्रमपि उत्सृजेत्, त्यजेत्। शास्त्रं हि प्रमाणभूतं प्रमायाः उत्पत्त्यर्थम्। प्रमा उत्पन्ना चेत् इतः परं किं शास्त्रेण? अतः तस्य त्यागः उक्तः। अग्रे अस्मिन्नेव अर्थे श्रुत्यन्तरं वर्तते ब्रह्मबिन्दूपनिषदि। ग्रन्थमभ्यस्य मेधावी ज्ञानविज्ञानतत्परः फलालमिव धान्यार्थी त्यजेत् ग्रन्थविशेषतः। सैवर्थ ग्रन्थमभ्यस्य मेधावी, मेधावी ग्रन्थम् अभ्यस्य शास्त्राण्यधीत्य ज्ञानविज्ञानतत्परः। किमर्थं शास्त्राणि अध्येतव्यानि? ज्ञानविज्ञानतत्परः। ज्ञानविज्ञानयोरपेक्षा वर्तते। ज्ञाने विज्ञाने च तात्पर्यं निधाय ग्रन्थम् अभ्यसेत्। को भेदः ज्ञानविज्ञानयोः इति चेत् वस्तुतः भेदो नास्ति, किन्तु क्वचित् उक्तरीत्या द्वयमपि प्रयुज्यते। ज्ञानपदमपि अस्ति, विज्ञानपदमपि वर्तते। तदा पदार्थभेदं विना पदभेदः नायाति। तर्हि कश्चन अत्र पदार्थभेदोऽपि वक्तव्यः ज्ञानविज्ञानपदयोः। अतः
अन्यत्र भाष्यकार्यरुच्यते विज्ञानं नाम अनुभवात्मकं ज्ञानं साक्षात्काररूपं ज्ञानमिति तु परोक्षज्ञानमपि भवितुमर्हति अतः ज्ञानं विज्ञानसहितम् इति गीतायाम् उच्यते क्वचित् तु मोक्षे धीर्ज्ञानं विज्ञानं शिल्पनैपुणम् इत्युच्यते ये ज्ञानं मोक्षं जनयति अर्थात् या विद्या मोक्षं जनयति सा एव ज्ञानम् अन्या तु विद्या मोक्षं न जनयति अतएव मुण्डकोपनिषदि अपरा विद्या इत्युक्तम् एवञ्च अपरा विद्या नैव मोक्षस्य साधनं तस्मात् ज्ञानं नाम मोक्षसाधकं ज्ञानं मोक्षसाधिका विद्या विज्ञानं च अनुभवरूपम् एतदुभयं परोक्षज्ञानस्य अपरोक्षज्ञानस्य च इदं तु कोशवाक्यं तु ज्ञानविज्ञानयोः एवं भेदं वदति किन्तु अस्माकं भाष्ये यथा प्रदर्शितं तथा यदा विचारयामः परोक्षज्ञानम् अपरोक्षज्ञानं च अनन्तरं फलालमिव धान्यार्थी त्यजेत् ग्रन्थमशेषतः ज्ञानं जातं चेत् ग्रन्थं त्यजेत् ज्ञानोत्पत्त्यर्थं हि ग्रन्थाः ज्ञानमुत्पन्नं चेत् इतः परं ग्रन्थं स्वीकृत्य किं कुर्मः रोगनिवृत्त्यर्थम् औषधं स्वीक्रियते रोगः निवृत्तः तर्हि इतः परं किम् औषधस्वीकरणेन यथा अनेकेषु लौकिक विषयेषु नौकया नद्यां गच्छति तीरं प्राप्नोति यदा तीरं प्राप्तम् इतः परं नौकया किं प्रयोजनं तद्वत् ज्ञानम् उत्पन्नं चेत् इतः परं किं ज्ञानसाधने अतः शास्त्रं वा भवति तत् अत्युत्तमः ग्रन्थो वा भवतु तेन अस्य प्रयोजनं किमपि नास्ति तर्हि तद् ग्रन्थं सर्वम् अग्नौ स्थापयेद्वा इति चेत् सः अभिप्रायेण तैः ग्रन्थैः प्राप्तव्यम् अस्य किमपि नास्ति अन्येषां तु भवितुमर्हति अज्ञानात् अतः तत्र दृष्टान्तः दीयते फलालमिव धान्यार्थी यथा धान्यं यः अर्थयति इच्छति सः यदा धान्यं स्वीकृतवान् तदा फलालसहितमासीत् तुष इत्युच्यते यदा तण्डुल प्राप्तीच्छया सह धान्यं स्वीकृतवान् तण्डुलश्च लब्धः तुषविमोको जातः तर्हि तण्डुलं स्वीकृत्य तुषं त्यजति तद्वत् ज्ञानार्थी ज्ञानं प्राप्य ज्ञानसाधनानि त्यजति अन्यत्र मुण्डकोपनिषदि उच्यते तमेव धीरो विज्ञाय प्रज्ञां कुर्वीत ब्राह्मणः नानुध्यायात् बहून् शब्दान् वाचो विग्लापनं हि तत् एवमस्ति इदमपि बृहदारण्यकवाक्यं तमेव धीरो विज्ञाय प्रज्ञां कुर्वीत ब्राह्मणः ब्राह्मणः ब्रह्मजिज्ञासुः ज्ञानार्थी सन् किं कुर्यात् तमेव विज्ञाय तम् आत्मानं विज्ञाय अनन्तरं किं कर्तव्यम् अरे ज्ञानमुत्पन्नं चेत् अनन्तरं किमपि कर्तव्यं नास्ति खलु तर्हि विज्ञाय एवं कुर्यात् इत्यस्य कोऽर्थः चेत् ज्ञानं नाम अविद्यानिवर्तकं तु ज्ञानम् अपरोक्षज्ञानमेव तस्मात् अपरोक्षज्ञानम् इतोपि प्राप्तव्यं वर्तते तम् आत्मानम् आदौ परोक्षतया विज्ञाय तथापि न कृतकृत्यता इतोपि अस्ति कर्तव्यम् प्रज्ञां कुर्वीत ब्राह्मणः प्रज्ञां नाम परोक्षज्ञानोत्पत्तेरनन्तरम् अपरोक्षज्ञानोत्पत्तये यदनुष्ठीयते तदेव प्रज्ञा अर्थात् ज्ञान जीव ब्रह्मैक्य विषयक ज्ञान प्रवाह यथा निधिध्यासनम् इत्युच्यते तथा क्रियमाणे एव अग्रे ज्ञानमुत्पद्यते तस्मात् ब्राह्मणः तत् कुर्यात् किन्तु नानुध्यायात् बहून् शब्दान्
एतावता ज्ञानोत्पत्तये शास्त्रम् अपेक्षते इति तु सत्यं, तथापि ज्ञानोत्पत्तिरेव खलु मुख्या, न तु शास्त्राध्ययनं। शास्त्राध्ययनं हि ज्ञानप्राप्त्यर्थं। तर्हि ज्ञानप्राप्तये यदा शास्त्र अध्ययनं क्रियते तत्र खलु तात्पर्यं भवेत्। केवलं शास्त्राध्ययनं न लक्ष्यं भवेत्। शास्त्राध्ययनं तु उपायभूतम्। उपेयं किं? ज्ञानं। ज्ञानस्य उपेयस्य प्राप्तये शास्त्रज्ञानम् उपायः। अतः ज्ञानं प्राप्तं चेत् किम् इतः परं पुनः अध्ययनेन? नानुध्यायात् बहून् शब्दान् न अनुध्यायात्। बहूनां शास्त्राणाम् अध्ययनम् इतः परं नापेक्षितम्। वाचो विक्लापनं तत् बहूनां शब्दानाम् अध्ययनम् अर्थात् शास्त्राणाम् अध्ययनं ज्ञानिदृष्ट्या तत्तु वाचः विक्लापनं नाम श्रमः। ग्लै म्लै हर्षक्षये इति धातुः। एवञ्च विज्ञापनं नाम केवलं वाचः श्रममात्रं जनयति। उपनिषत्सु तत्र तत्र उच्यते यद्यपि अध्ययनम् अपेक्षितं तथापि अध्ययनं तु साधनं न तु साध्यम्। अतः अध्ययनेनैव सर्वं सिद्धम् अथवा सिद्ध्यति इति न। अध्ययनेनापि अध्ययनोत्तरमपि किञ्चित् कर्तव्यं वर्तते। तथापि तदुपेक्ष्य यदि केवलम् अध्ययनम् एव करोति आजीवनं तर्हि तेन अध्ययनेन किमपि न सिद्ध्यति, केवलं श्रममात्रं भवति। अत एव वयम् अनेकत्र कथा शृणुमः। यथा छान्दोग्योपनिषदि नारदः सनत्कुमारं वदति, अहं बहु जानामि, ऋग्वेदं भगवोऽध्येमि इत्यारम्भः। ऋग्वेदं जानामि, यजुर्वेदं जानामि, अन्यत् बहु जानामि। एवञ्च बहवः विषयाः मया लौकिकाः शास्त्रीयाश्च ज्ञायन्ते, तर्हि किमर्थम् आगतः मम समीपे इति सनत्कुमारः पृच्छति। सत्यम्, अहम् एतादृशं सर्वं विषयं जानामि, अनात्मजातं सर्वं जानामि, आत्मानं तु न जानामि। अत एव मम शोकः न निवृत्तः। तरति शोकम् आत्मवित्। आत्मज्ञानी शोकं तरति, शोकान् निवृत्तो भवति। मम तु बहूनां ग्रन्थानां शास्त्राणां वा अध्ययनं यद्यपि वर्तते तथापि आत्मज्ञानं नास्ति। तस्मात् पुनः पुनः अध्ययनेनैव ज्ञानं जायते, मोक्षः जायते इति न चिन्तनीयम्। अध्ययनं यद्यपि अपेक्षितं तथापि काचित् सीमा वर्तते, ज्ञानोत्पत्तिपर्यन्तम् इति। तथा च इदं बृहदारण्यकोपनिषद्वाक्यं जातम् अस्मिन्नेव अर्थे, तमेवैकं विजानीथ ह्यन्या वाचो विमुञ्चथ यच्छेद्वां मनसि प्राज्ञः इत्याद्याः श्रुतयः स्फुटाः। अन्यत् श्रुतिद्वयम् अत्र उदाह्रियते। तत्र प्रथमं तु वाक्यं मुण्डकोपनिषदि विद्यमानं, तमेवैकं जानथ आत्मानम् अन्या वाचो विमुञ्चथ अमृतस्यैष सेतुः इति तत्रैव अग्रे अस्ति। तमेवैकं जानथ आरम्भः, यस्मिन् द्यौः पृथिवी चान्तरिक्षम् ओतं मनः सह प्राणैश्च सर्वैः तमेवैकं जानथ आत्मानम्। यस्मिन् आत्मनि परमात्मनि भूरादयो लोकाः निविष्टाः। अर्थात् भूतभौतिकरूपम् इदं जगन्निविष्टम्। कुतः? तदेव तस्य कारणं। कारणं हि कार्यं तिष्ठति। अतः इदं सर्वं कार्यं यस्मात् जातं, यस्मिन्नेव च स्थितं तमेव आत्मानं विजानीत, स एव आत्मा ज्ञातव्यः। कार्यविशिष्टतया प्रपञ्चः न ज्ञातव्यः, किन्तु कार्यं यस्माद् उत्पद्यते तज्ज्ञातव्यम्।
यतो वा इमानि भूतानि जायन्ते तद्विजिज्ञासस्व तद्ब्रह्म इति तैत्तरीयोपनिषत्। तथा च आत्मैव केवलं ज्ञातव्यः, अन्यत् सर्वम् आत्मनः उत्पन्नं वा भवतु अथवा अविद्यावशात् आत्मसम्बद्धतया वा प्रतीयतां, तथापि ज्ञातव्यं तु एकमेव तत्त्वं, तमेवैकं जानथ आत्मानं। तमेव एकं विजानीथ ह्यन्यावाचो विमुञ्चथ। हि अन्यावाच, अन्याः वाचः विमुञ्चथ, अन्यानि वचनानि त्यजन्तु। आत्मज्ञानम् अपेक्षितं, तदर्थं यत्नः क्रियताम्, एतद्व्यतिरिक्तं यद्यद्वर्तते तत्सर्वं त्यजन्तु इति मुण्डकोपनिषद् वदति। तमेवैकं जानथ आत्मानम् अन्यावाचो विमुञ्चथ अमृतस्यैष सेतुः इति अग्रे। एषः अमृतत्वस्य सेतुः, अर्थात् ज्ञानम् इदमेव मोक्षसाधनम् इति मुण्डकश्रुतिः। अनन्तरं यच्छेद्वां मनसि प्राज्ञः इत्याद्याश्रुते स्फुटात् काठकश्रुतिरियं। यच्छेद्वां मनसि प्राज्ञः तद्यच्छेत् ज्ञान आत्मनि, ज्ञानमात्मनि महति यच्छेत् तद्यच्छेत् शान्त आत्मनि इति वर्तते। अर्थः कः? मनसि इति दीर्घः श्रूयते, मनसि इति छान्दसं वैर्घ्यं मनसि इत्यर्थः। मनसि वाक् इति वर्तते, वाचम् इति द्वितीयान्ततया परिणामः कर्तव्यः। मनसि वाचं यच्छेत् नियच्छेत्, प्राज्ञः मनसि वाचं नियच्छेत्, वाचं मनसि नियच्छेत्। मनसि वागिन्द्रियं स्थापनीयम्। अस्यापि अर्थः मनसि वागिन्द्रियस्थापनं नाम किं तत् इति चेत्, जागृतदशायां वयं जानीमः सर्वाणि इन्द्रियाणि स्वस्वकार्यं कुर्वन्ति, वाक् स्वकार्यं करोति, अन्यदपि इन्द्रियं चक्षुर्वा श्रोत्रं वा, मनस्तु तदानीमपि कार्यं करोत्येव। किन्तु एवं सर्वाणि इन्द्रियाणि कार्यं कुर्वन्ति, तत्रापि विशिष्य वागिन्द्रियमपि कार्यं करोति चेत् तदा अवश्यं श्रमः जायते। वयं पश्यामः, बहुकालपर्यन्तं पुनः पुनः वागिन्द्रियं कार्यं करोति चेत् अवश्यं श्रमः जायते। अतः एवं रीत्या केवलं वाक् प्रयोगमात्रेण न किमपि सिद्ध्यति। यत्र यावत् वक्तव्यं तत्र तावदेव वक्तव्यं। वृथा उक्त्वा व्यर्थवचनप्रयोगेण किं सिद्ध्यति? अतः उच्यते यच्छेद् वाङ् मनसि। यदा वार्तालापं कुर्मः, वागिन्द्रियं कार्यं करोति चेत् एकः वक्ता अन्यं श्रोतारमुद्दिश्य वाक्यं प्रयुङ्क्ते, तदा किं भवति? एतद्वाक्यं श्रुत्वा सोऽपि किञ्चित् वदति, तस्य वाक्यं श्रुत्वा अयं किञ्चित् वदति। एवं चेत् अस्य चित्तम् एकाग्रं न भवति, विक्षेपः इतोपि जायते। तस्मात् प्रथमतः एतावद्वा कर्तव्यं मौनं। वागिन्द्रियं तथा स्वकार्ये न प्रवर्तेत, तत् वागिन्द्रियं मनसि नियच्छेत्, मनसि निग्रहं कुर्यात्। अर्थात् वागिन्द्रिय व्यापार परित्यागपूर्वकं केवलं मनोमात्रतया सह तिष्ठेत्। मनः तथा झटिति निगृहीतं न भवति, इतोपि प्रयत्नः कर्तव्यो वर्तते। प्रथमतः इदमुच्यते वागिन्द्रियव्यापाररहितो भूत्वा केवलं मनसा तिष्ठेत्। एवम् इमाः सर्वाः श्रुतयः कमर्थं वदन्ति इति चेत्, तत्त्वज्ञानादूर्ध्वं शास्त्रं वा भवतु अन्यद्यत्किञ्चित् तत्सर्वं त्याज्यमेव। अनन्तरम् अशास्त्रीयस्यापि द्वैतस्य अवान्तरभेदमाह। अशास्त्रीयमपि द्वैतं तीव्रं मन्दमिति द्विधा, कामक्रोधादिकं तीव्रं
मनोराज्यं तथेतरत् जीवसृष्टं द्वैतं शास्त्रीयम् अशास्त्रीयं चेति द्विविधम् तत्र शास्त्रीयम् इदानीं गुरुवाक्योपदेशः इति उक्तमेव अशास्त्रीयं किं भवति इति चेत् शास्त्रीयमपि पुनर्द्विविधम् कथं द्वैतम् अशास्त्रीयं द्वैतं तीव्रं मन्दमिति द्विधा तस्य विवरणं करोति कामक्रोधादिकं तीव्रं कामक्रोधादिकं तीव्रं कामक्रोधादयः केन सृज्यन्ते जीवेन जीवः खलु कामयते इच्छति जीव एव क्रुध्यति तस्यैव क्रोधः जायते एवं कामक्रोधादयः लोके वयं पश्यामः कामक्रोधादयः जीवधर्माः एवं सति कामक्रोधादीनां तीव्रमिति संज्ञा प्रदत्ता यतः एतत् तथा चित्तं क्षोभयति कञ्चन अर्थं सः प्राप्तुम् इच्छति चेत् सः अर्थः कथं प्राप्येत इति तत्रैव मनः पुनः पुनश्चिन्तयति तर्हि तस्मिन् अवसरे अन्यद् बोध्यते चेदपि मनसि न गच्छति यतः प्राप्तव्ये अर्थे एव तथा तस्य मनः संलग्नं वर्तते एवम् अन्यत्रापि उच्यते यथा न्यायशास्त्रे किं कस्य प्रतिबन्धकं भवति इति विचारावसरे उच्यते इदमस्य प्रतिबन्धकम् एतद् भवति चेदस्य प्रतिबन्धो भवति इत्यादिकम् उक्त्वा अन्ते उच्यते एकं किञ्चिदस्ति तत् सर्वस्यापि सर्वदा प्रतिबन्धकं किं तत् कामिनी जिज्ञासा सर्वजिज्ञासा प्रतिबन्धिका कश्चित् पुरुषः कामिनीं चिन्तयति चेत् तर्हि सा चिन्ता अथवा सा जिज्ञासा इतरस्य सर्वस्यापि बाधकं भवति अतः कामस्य तथा सामर्थ्यं यत् सुतरां मनोनिग्रहे वा ज्ञानप्राप्तौ वा तत् सुतरां बाधकं भवति एवं क्रोधोऽपि यथा गीतायाम् उक्तं ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽपि जायते सकोऽर्थः कामात् क्रोधोऽपि जायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति कामः अन्ते बुद्धिनाशः कोऽपि मम बुद्धिनाशो भवतु इति न प्रवर्तते तर्हि कथं बुद्धिनाशो जातः यदि चेत् प्रथमतः भवति कामः ततः पूर्वं भवति सङ्गः सङ्गात् सञ्जायते कामः यदा सक्तिः आसक्तिर्भवति क्वचित् विषये प्रथमतः केवलं मनः किञ्चिदिव तत्र लग्नं भवति किन्तु गच्छति काले तस्मिन् अर्थे सौन्दर्यं वर्तते तन्मया प्राप्तव्यम् इति इच्छया कामः इच्छा जाता इदं वस्तु मया अपेक्षते इदं मदीयं भवति ध्यायतो विषयान् पुंसः प्रथमं विषयं चिन्तयति तेन तत्र सक्तिः आसक्तिः जायते योगे वयं तथैव खलु पश्यामः प्रथमतः इदं किमिति केवलम् एकवारं चिन्तनं भवति अनन्तरं त्यजामः किन्तु यदा तत् वस्तु मम सुखजनकम् अनेन मम किञ्चित् प्रयोजनं सिद्ध्यति इति विचारः प्रारब्धः इतोपि मनः तत्र लग्नम् एवञ्च आदौ ध्यानं नाम केवलं विषयचिन्तनं तेन आसक्तिः संगात् संजायते कामः अस्तु संगः जातः इतः परं किम् संगात् संजायते कामः इच्छा उत्पद्यते इच्छा भवति चेत् इष्टं सर्वं प्राप्यते वा तदानीं कामात् क्रोधोऽपि जायते कामितस्य इष्टस्य विषयस्य अप्राप्तौ सत्यां क्रोधः भवति एवम् अग्रे क्रोधात् भवति सम्मोहः असम्मोहात् स्मृतिविभ्रमः इत्यादिकम् तथा च एतत् सर्वं तु अत्यन्तं
ज्ञानप्राप्तेः मनोनिग्रहस्य वा अत्यन्तमेव बाधकं तस्मात् तीव्रम् इति संहितम्। अग्रे मनोराज्यं तथेतरत् इतरद्वर्तते किञ्चित् राम इतरस्य पूर्वं तीव्रमुक्तं खलु मन्दम् इदं यद्यपि इदमपि बाधकमेव तथापि तथा तीव्रं नास्ति। मनोराज्यं तथेतरत् मनसा एव वयम् इदं मम सुखजनकम् इति स्वयं कल्पयामः तदा मनसा कल्पितं तत् सर्वं यद्यपि किमपि न साधयति प्रत्युत आत्मब्रह्मविचारे बाधकमेव भवति। तथा कामक्रोधादिकं यथा बाधकं तथा केवलं मनसा कल्प्यमानं वस्तु बाधकं न भवति। केवलं तत् समयस्य हानिं करोति। तेन आत्मब्रह्मविचारः विचारे मनः न प्रवर्तते एतावदस्ति। किन्तु यथा कामक्रोधादिकं तथा मनोराज्यं न भवति। अतः तत् मन्दम् इति संहितम्। अग्रे किमनयोः शास्त्रीयद्वैतस्य इव तत्त्वबोधोत्तरकालमेव हेयत्वं नीत्याह उभयं तत्त्वबोधात् प्राक् निवार्यं बोधसिद्धये शमः समाहितत्वं च साधनेषु श्रुतं यतः। शास्त्रीयद्वैतस्य इव तत्त्वबोधोत्तरकालमेव हेयत्वम् इति शङ्का। अर्थात् पूर्वमुक्तं खलु शास्त्रीयं द्वैतं तत्त्वबोधपर्यन्तम् अपेक्षितम् अनन्तरमेव तद्धेयम्। तद्वत् इदमपि कामक्रोधादिकं वा तत्त्वबोधपर्यन्तम् उपादेयम् अनन्तरं हेयम् तथा न। उभयं तत्त्वबोधात् प्राक् निवार्यं बोधसिद्धये। उभयमपि बोधस्य सिद्धेः प्राक् ज्ञानस्य उत्पत्तेः पूर्वमेव इदम् उभयमपि निवार्यमेव मन्दं वा तीव्रं वा। उभयं तत्त्वबोधात् प्राक् पूर्वं बोधसिद्धये निवार्यं। यतः कामक्रोधादिकं वर्तते एवं मनसा कल्पितं बहु वर्तते तर्हि कथं वा चित्तम् एकाग्रतया तिष्ठेत्, कथं वा ज्ञानम् उत्पद्येत। अतः ज्ञानोत्पत्तिं यः इच्छति सः बोधसिद्धये ज्ञानं प्राप्तुम् अवश्यं दृश्यते त्वग्रेया बुद्ध्या इति श्रुतेः बुद्धेः ऐकाग्र्यं सम्पादयेत्। तच्च ऐकाग्र्यं कामक्रोधादीनां सत्त्वे न भवति। तस्मात् उभयं तत् निवार्यम्। शमः समाहितत्वं च प्राङ्निवारणं किमर्थमित्यत आह बोधसिद्धये इति। तत्र लिङ्गमाह शम इति। यतः तत्त्वबोधात् प्राक् तयोर्हेयत्वं तत एव नित्यानित्यवस्तुविवेकादिब्रह्मज्ञानसाधनेषु मध्ये शान्तः समाहितिः इति पदाभ्यां शान्तिसमाधी श्रूयेते। अत्र प्रमाणं वदति पूर्वोक्ते अर्थे। अर्थः एवमस्ति शमः समाहितत्वं च यतः साधनेषु श्रुतं। यतः साधनेषु शमः समाहितत्वं च श्रुतं ततः तत्त्वबोधात् प्राक् उभयं निवार्यम् इत्यन्वयः। किं तत्र श्रुतम् इति चेत् साधनचतुष्टयम् इति इदं वेदान्तशास्त्रे प्रसिद्धं वर्तते। तत्र नित्यानित्यवस्तुविवेकः, इहामुत्रार्थफलभोगविरागः, शमादिषट्कं, मुमुक्षुत्वं चेति चत्वारि साधनानि। अस्य अर्थम् इदानीं विस्तरेण न वदामि, प्रायः ज्ञायते एव। किन्तु किमर्थमिदम् उक्तमिति चेत् तेषां मध्ये साधनानां मध्ये द्वयम् उक्तं शमः समाहितत्वमिति तदिह अपेक्षते। तदुभयं कुत्र उक्तम् इति चेत् एकं बृहदारण्यकवाक्यमस्ति खलु। तत्र शान्तो दान्त उपरतस्थितिक्षुः श्रद्धावित्तः समाहितो भूत्वा आत्मन्येवात्मानं पश्येत्। शान्त अतएव शमदमादिकम् अनेनैव वाक्येन लब्धम्। शान्तः दान्तः इत्येवम्।
तत्र शान्तः इति वर्तते। अग्रे गत्वा समाहितो भूत्वा इत्यपि वर्तते। श्रद्धावित्तः इत्यपि अस्ति एव, क्वचित् श्रद्धावित्तः इत्यस्ति। शमः अनन्तरं समाधि, एतदुभयं तु अस्ति एव। शमः समाहितत्वञ्च, शमः अपि तत्र साधनतया श्रूयते। तत्र शमो नाम कः इति चेत् एवं शमदमयोः भेदः प्रदर्श्यते। अन्तरिन्द्रियनिग्रहः शमः, बहिरिन्द्रियनिग्रहो दमः। तर्हि शान्तः आत्मनि आत्मानं पश्येत्, शान्तः पश्येत्। शान्तः सन् भवति चेदेव द्रष्टुं शक्नोति। अत एव कठोपनिषदि नाशान्तमनसो वापि प्रज्ञानेनैनमाप्नुयात्। तत्र नाविरतो दुश्चरितात्, नाशान्तो नासमाहितः। कः न प्राप्नोति इति आदौ उच्यते। यः दुश्चरितात् न विरतः, यश्च अशान्तः, यश्च न समाहितः, अर्थात् यस्य मनः न समाहितं, सः नाशान्तमनसो वापि, यस्य मनः न शान्तं, तदग्रे उच्यते। तस्य विवरणं शान्तः न इत्यस्य कोऽर्थः, यस्य मनः न शान्तं। नाशान्तमनसो वापि, तर्हि कः प्राप्नोति? प्रज्ञानेनैनमाप्नुयात्, प्रज्ञानेनैव आप्नुयात्। ज्ञानम् एकमेव साधनं, तस्य च ज्ञानस्य सिद्धये शमदमादिकम् अपेक्षितम्। अतः शान्तः उभयत्राप्यस्ति। समाहितः, समाहितो भूत्वा, समाहितत्वं नाम किं? मनसः एकाग्र्यम्, इदमेव समाधि इत्युच्यते, समाधानम् इति वा उच्यते। तथा च साधनेषु यस्मात् शान्तिः पठिता एवं समाधिश्च पठितः, तस्मात् अवश्यमेव काम क्रोधादीनां त्यागपूर्वकं मनसि शान्तता आनीया, तदा मनः एकाग्रं भवति। तथा च शान्तः एकाग्रः सन् आत्मानं द्रष्टुं शक्नोति। अग्रे इतोपि अनुवर्तते अयमेव विषयः। अस्तु, अत्र स्थापयामः। भवतां प्रश्नाः सन्ति चेत् पृच्छन्तु। महोदय, पलालम् इत्युक्ते किमिति? पलालम् तुषः इत्युच्यते खलु, धान्यानाम् उपरि भागे भवति। आमाम्। महोदय, उपाददीत इत्युक्ते उपादानं कुर्यात्। उपादत्ते इति भवति खलु, दटि। उपादत्ते, अस्तु महोदय। उपादत्ते इत्यस्य स्वीकरोति इत्यर्थः। अस्तु महोदय। उपाददीत लिङ् भवति, उपादानं कुर्यात्, स्वीकुर्यात्। अस्तु महोदय। अस्तु, प्रश्नाः समाप्ताश्चेत् मङ्गलं वदतु। महोदय, महाराजेन उक्तं भवान् असैन्मेण्ट् ददातु इति मिड् टर्म् परीक्षायां। किमिति? असैन्मेण्ट् मिड् टर्म् परीक्षा अस्ति अस्माकं। न श्रुतं। महाराजेन उक्तम् असैन्मेण्ट् ददातु, अस्माकं मिड् टर्म् परीक्षा अस्ति। नेट् परीक्षा अस्ति इति वा? मिड् टर्म्। अस्तु, तेन किम्? महाराजेन उक्तं भवान् असैन्मेण्ट् ददातु इति। तानेव पृच्छतु तद्विषये। परीक्षा असैन्मेण्ट् इत्यादि विषये मम ज्ञानं नास्ति। तत्र विश्वविद्यालयस्य व्यवस्था कथं वर्तते इति तेषां समीपे एव पृच्छतु। अतः मम कृते तादृशः निर्देशः कोऽपि नास्ति असैन्मेण्ट् परीक्षा इत्यादि विषये। तानेव पृच्छतु। अस्तु। अस्तु, समापयतु। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने
सविलासमहामोह ग्राहग्रासैककर्मणे ॐ शान्ति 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्ता सा